श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु। लीलबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु। शरणागत दीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोवतु। सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु। ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु। शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोवतु।